गुरवे सर्वलोकानां विषये भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगदपितरौ वन्दे पार्वती परमेश्वरौ। चित्रं वडतरोर्मूले वृद्धा शिष्या गुरुरिवा गुरोस्मौनव्याख्यानं शिष्यास्तु छिन्नसंशयाः। 5 6 2 3 5 6 2 3 ഏഴാം പഞ്ചാതി. ഓം അന്നമവരുന്ധേ പാത്രാണി ഭവന്തി പാത്രേ വാ അന്നമദ്യത്തെ സയോന്യേവാന്നമവരുന്ധേ ആദ്വാദശാത് പുരുഷാദന്നമത്തി അഥോ പാത്രാന്ന ഛിദ്യത്തെ യസ്യൈതാ ഉപധീയന്ത്തെ യ ഉചൈന ഏവം വേദ കുംഭാശ്ച കുംഭീശ്ച മിഥുനാനി ഭവന്തി മിഥുനസ്യ പ്രജാത്യൈ പ്രപ്രജയാ പശുഭിർമിഥുനൈർജായത്തെ യസ്യൈതാ ഉപധീയന്ത്തെ യ ഉചൈന ഏവം വേദ ശുഗ്വാ അഗ്നിഃ സോധ്വർയും യജമാനം പ്രജാശുചാർപ്പയതി യദപ ഉപദധാതി ശുചമേവാസ്യ ശമയതി നാർത്തിമാർച്ഛത്യധ്വർയുർന യജമാനഃ ശാമ്യന്തി പ്രജാ യത്രൈതാ ഉപധീയന്ത്തെ അപാം വാ ഏതാനി ഹൃദയാനി യദേതാ ആപോ യദേതാ അപ ഉപദധാതി ദിവ്യാഭിരേവൈനാഃ സഗം സൃജതി
यातिरेवैना सर्वं सृजति वर्षुकः पर्जन्यो भवति वर्षुकः पर्जन्यो भवति वर्षुकः पर्जन्यो भवति यो वा एतासामायतनम् यो वा एतासामायतनं यो वा एतासामायतनं क्लिप्तिं वेदायतनवान् भवति वेदायतनवान् भवति वेदायतनवान् भवति कल्पते स्मा अनुसीतमुपदधाति कल्पते स्मानुसीतमुपदधाति कल्पते स्मानुसीतमुपदधाति एतद्वा आसामायतनम् एतद्वा आसामायतनम् एतद्वा आसामायतनम् एषा क्लृप्तिर्य एवं वेद एषा तद्धिर्य एवं वेद एषा तद्धिर्य एवं वेद आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति कल्पते स्मै द्वन्द्वमन्या उपदधाति कल्पते स्मै द्वन्द्वमन्या उपदधाति कल्पते स्मै द्वन्द्वमन्या उपदधाति चतस्रो मध्ये धृत्यै तदसो मध्ये तद्यै तदसो मध्ये तद्यै अन्नौ वा इष्टका एतत् खलु वै अन्नं वा इष्टका एतत् खलु वै अन्नं वा इष्टका एतत् खलु वै साक्षादन्नय्यदेशचरुः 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 यदेतञ्चरुमुपदधाति यदेदं चरुमुपदधाति यदेदं चरुमुपदधाति साक्षादेवास्मा अन्नमवरुन्धे साक्षादेवास्मा अन्नमवरुन्धे साक्षादेवास्मा अन्नमवरुन्धे मध्यत उपदधाति मध्यत उपदधाति मध्यत उपदधाति मध्यत एवास्मा अन्नं दधाति यत एवास्मा अन्नं दधाति मध्यत एवास्मा अन्नं दधाति तस्मान्मध्यतो न मद्यते तस्मान्मध्यतो न मद्यते तस्मान्मध्यतो न मद्यते बार्हस्पत्यो भवति बृहस्पत्यो भवति बृहस्पत्यो भवति ब्रह्म वै देवानां बृहस्पतिः ब्रह्म वै देवानां बृहस्पतिः ब्रह्म वै देवानां बृहस्पतिः ब्रह्मणैवास्मा अन्नमवरुन्धे ब्रह्मणैवास्मा अन्नमवरुन्धे ब्रह्मणैवास्मा अन्नमवरुन्धे ब्रह्मवर्चसमसि ब्रह्मवर्चसा यत्त्वेत्याह ब्रह्मवर्चसमसि ब्रह्मवर्चसायि ब्रह्मवर्चसा यद्वेद्याः ब्रह्मवर्चसमसि ब्रह्मवर्चसा यद्वेद्याः तेजस्वी ब्रह्मवर्चसी भवति तेजस्वी ब्रह्मवर्चसी भवति तेजस्वी ब्रह्मवर्चसी भवति यस्यैष उपधीयते य उचैनमेवं वेद यस्यैष उपधीयते य उचैनमेवं वेद यस्यैष उपधीयते य उचैनमेवं वेद अमृतमस्मै जायते यस्यैता उपधीयन्ते अमृतमस्मै
अमृतमस्मै जायते यस्यैतामुपधीयन्ते य उपर्जन्य उपदधाति साक्षात् सप्तचत्वारिगं षच्च य उपर्जन्य उपदधाति साक्षात् सप्तचत्वारिगं षच्च य उपर्जन्य उपदधाति साक्षात् सप्तचत्वारिगं षच्च भूतेष्टका उपदधाति भूतेष्टका उपदधाति अत्र वै मृत्युर्जायते अत्र वै मृत्युर्जायते यत्र यत्रैव मृत्युर्जायते यत्र यत्रैव मृत्युर्जायते तत एवैनमवयजते तस्मादग्निचित् सर्वमायुरेति सर्वे ह्यस्य मृत्यवो वेष्टाः तस्मादग्निचिन्नाभिचरितवै प्रत्यगेनमभिचारस्तृणुते सूयते वा एष यो अग्निञ्चिनुते देवसुवामेतानि हवीगंषि भवन्ति एतावन्तो वै देवानागं सवाः त एवास्मै सवान् प्रयच्छन्ति त एनगं सुवन्ते सवो अग्निर्वरुणसवः राजसूयं ब्रह्मसवश्चित्यः देवस्य त्वा सवितुः प्रसव इत्याह सवितृप्रसूत एवैनं ब्रह्मणा देवताभिरभिषिञ्चति अन्नस्यान्नस्याभिषिञ्चति अन्नस्यान्नस्यावरुध्यै पुरस्तात् प्रत्यञ्चमभिषिञ्चति
पुरस्ताद्धि प्रतीचीनमन्नमद्यते शीर्षतोऽभिषिञ्चति शीर्षतो ह्यन्नमद्यते आमुखादन्ववस्रावयति मुखत एव स्म अन्नाद्यं दधाति अग्नेस्त्वा साम्राज्येनाभिषिञ्चामीत्याह एष वा अग्नेः सवः तेनैवैनमभिषिञ्चति बृहस्पते स्त्वा साम्राज्येनाभिषिञ्चामीत्याह ब्रह्म वै देवानां बृहस्पतिः ब्रह्मणैवैनमभिषिञ्चति इन्द्रस्य त्वा साम्राज्येनाभिषिञ्चामीत्याह इन्द्रियमेवास्मिन्नुपरिष्टाद् दधाति एतद्वै राजसूयस्य रूपम् य एवं विद्वानग्निं चिनुते उभावेव लोकावभिजयति यश्च राजसूयेने जानस्य यश्च अग्निचित इन्द्रस्य सुषुबाणस्य दशधेन्द्रियं वीर्यं परापतत् तद्देवासौत्रामण्या समभरन्
सूयते वा एषयो अग्निञ्चिनुते सूयते वा एषयो किञ्चिनुते सूयते वा एषयो किञ्चिनुते अग्निञ्चित्वासौ ओद्रामण्यायजेत अग्निञ्चित्वासौ ऊर्ध्वमण्यायजेत अग्निञ्चित्वासौ ऊर्ध्वमण्यायजेत इन्द्रियमेव वीर्यगं सम्भृत्यात्मन् धत्ते इन्द्रियमेव वीर्यगं सम्भृत्यात्मन् धत्ते इन्द्रियमेव वीर्यगं सम्भृत्यात्मन् धत्ते त एवान्ववस्रावयत्येतद् अष्टाचत्वारिगंशच्च स एवान्ववस्रामयत्येतदष्टाचत्वारिंशच्च स एवान्ववस्रामयत्येतदष्टाचत्वारिंशच्च सजोरब्दो यावभिः सजोरब्दो यावभिः सजोरब्दो यावभिः सजोरुषा अरुणिभिः सजोरुषा अरुणिभिः सजोरुषा अरुणिभिः सजोः सूर्य एतशेन सजोः सूर्य एतशेन सजोः सूर्य एतशेन सजोषावश्विनादगंसोभिः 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 सजोरग्निर्वै ईश्वानरः सजोरग्निर्वै ईश्वानरः सजोरग्निर्वै ईश्वानरः इडाभिर्घृतेन स्वाहा इडाभिर्घृतेन स्वाहा इडाभिर्घृतेन स्वाहा संवत्सरो वा अब्दः संवत्सरो वा अब्दः संवत्सरो वा अब्दः मासा अयावा उषा अरुणी मासा अयावा उषा अरुणी मासा अयावा उषा अरुणी सूर्य एतश इमे अश्विना सूर्यकेतशहिने अश्विनाः सूर्यकेतशहिने अश्विनाः संवत्सरो अग्निर्वै ईश्वानरः संवत्सरो अग्निर्वै ईश्वानरः संवत्सरो अग्निर्वै ईश्वानरः पशव इडा पशवो घृतम् पशव इडा पशवो घृतम् पशव इडा पशवो घृतम् संवत्सरं पशवो नु प्रजायन्ते संवत्सरं पशवो नु प्रजायन्ते संवत्सरं पशवो नु प्रजायन्ते संवत्सरेणैवास्मै पशून् प्रजनयति संवत्सरेणैवास्मै पशून् प्रजनयति संवत्सरेणैवास्मै पशून् प्रजनयति दर्भस्तम्भे जुहोति दर्भस्तम्भे जुहोति दर्भस्तम्भे जुहोति यद्वा अस्या अमृतम् यद्वा अस्या अमृतम् यद्वा अस्या अमृतम् यद्वीर्यं तद्दर्भास्तस्मिन् जुहोति यद्वीर्यं तद्दर्भास्तस्मिन् जुहोति यद्वीर्यं तद्दर्भास्तस्मिन् जुहोति प्रैव जायतेन्नादो भवति प्रैवजायते नादो भवति प्रैवजायते नादो भवति यस्यैवं जुह्वत्येता वै देवता आह यस्यैवं
अग्नेः पुरस्ताद्भागाः अग्ने पुरस्तात् भागाः अग्ने पुरस्तात् भागाः ता एव प्रीणाति एव प्रीणाति ता एव प्रीणाति अथो चक्षुरेवाग्नेः पुरस्तात् प्रतिदधाति अथो चक्षुरेवाग्ने पुरस्तात् प्रतिदधाति अथो चक्षुरेवाग्ने पुरस्तात् प्रतिदधाति अनन्धो भवति य एवं वेद अनन्तो भवति य एवं वेद अनन्तो भवति य एवं वेद आपो वा इदमग्रे सलिलमासीत् आपो वा इदमग्रे सलिलमासीत् आपो वा इदमग्रे सलिलमासीत् स प्रजापतिः पुष्करपर्णे स प्रजापतिः पुष्करपर्णे स प्रजापतिः पुष्करपर्णे वातो भूतो लेलायत् वातो भूतो लेलायत् वातो भूतो लेलायत् स प्रतिष्ठान्नाविन्दत सप्रतिष्ठान्नाविन्दता सप्रतिष्ठान्नाविन्दता स एतदपाङ्कुलायमपश्यत् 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 तस्मिन्नग्निमचिनुत तस्मिन्नग्निमचिनुता तदियमभवत् इयमभवत् तदियमभवत् ततो वै स प्रत्यतिष्ठत् ततो वै सम्प्रत्यतिष्ठत् ततो वै सम्प्रत्यतिष्ठत् यां पुरस्तादुपादधात् यां पुरस्तादुपादधात् यां पुरस्तादुपादधात् तच्छिरोऽभवत् शिरोभवत् तच्छिरोभवत् सा प्राचीदिज्ञां दक्षिणत उपादधात् सा प्राचीदिज्ञां दक्षिणत उपादधात् सा प्राचीदिज्ञां दक्षिणत उपादधात् स दक्षिणः पक्षो भवत् दक्षिणः पक्षो भवत् स दक्षिणः पक्षो भवत् सा दक्षिणादिज्ञां पश्चादुपादधात् सा दक्षिणादिज्ञां पश्चादुपादधात् सा दक्षिणादिज्ञां पश्चादुपादधात् तत्पुच्छमभवत् तत्पुच्छमभवत् सा प्रतीचीदिज्ञामुत्तरत उपादधात् सा प्रतीचीदिज्ञामुत्तरत उपादधात् सा प्रतीचीदिज्ञामुत्तरत उपादधात् स उत्तरः पक्षो भवत् उत्तरः पक्षो भवत् स उत्तरः पक्षो भवत् सोदीचीदिज्ञामुपरिष्टादुपादधात् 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 तत्पृष्ठमभवत् तत्पृष्ठमभवत् सोर्ध्वादिघियं वा अग्निः सोर्ध्वादिगियं वा अग्निः पञ्चेष्टकस्तस्मात् पञ्चेष्टकस्तस्मात् यदस्यां खनन्ति
अभीष्टकान् त्रन्दन्ति अभीष्टकान् त्रन्दन्ति अभीष्टकान् त्रन्दन्ति अभिशर्करागं सर्वा वै अभिशर्करागं सर्वा वै अभिशर्करागं सर्वा वै इयं वयोभ्यो नक्तं दृशेदीप्यते नवयोभ्यो नक्तं दृशेदीप्यते इयं वयोभ्यो नक्तं दृशेदीप्यते तस्मादिमां वयागुंसि तस्मादिमां वयागुंसि तस्मादिमां वयागुंसि नक्तन्नाध्यासते नक्तं नाध्यासते नक्तं नाध्यासते य एवं विद्वान् अग्निञ्चिनुते य एवं विद्वान् अग्निञ्चिनुते य एवं विद्वान् अग्निञ्चिनुते प्रत्येव तिष्ठत्यभिदिशो जयति प्रत्येव तिष्ठत्यभिदिशो जयति प्रत्येव तिष्ठत्यभिदिशो जयति आग्नेयो वै ब्राह्मणः आग्नेयो वै ब्राह्मणः आग्नेयो वै ब्राह्मणः तस्मात् ब्राह्मणाय सर्वासु तस्मात् ब्राह्मणाय सर्वासु तस्मात् ब्राह्मणाय सर्वासु दिक्ष्वर्धुकग्स्वामेव इक्ष्वर्धुकग्स्वामेव इक्ष्वर्धुकग्स्वामेव तद्दिशमन्वेत्यपां वै तद्दिशमन्वेत्यपां वै तद्दिशमन्वेत्यपां वै अग्निः कुलायम् अग्निकुलायम् तस्मादापोऽग्निगंहारुकाः स्वामेव तद्योनिं प्रविशन्ति स्वामेव तद्योनिं प्रविशन्ति स्वामेव तद्योनिं प्रविशन्ति यदलेलायत्स उत्तरतः यदलेनायत्स उत्तरतः यदलेनायत्स उत्तरतः उपादधादेव त्वात्रिगुंशच्च उपादधादेव त्वात्रिगुंशच्च उपादधादेव त्वात्रिगुंशच्च संवत्सरमुख्यं भृत्वा संवत्सरमुख्यं कृत्वा संवत्सरमुख्यं कृत्वा द्वितीये संवत्सरे द्वितीये संवत्सरे आग्नेयमष्टाकपालं निर्वपेत् आग्नेयमष्टाकपालं निर्वपेत् ऐन्द्रमेकादशकपालं वैश्वदेवं द्वादशकपालम् इंद्रमेकादशकपालं वैश्वदेवं द्वादशकपालम् इंद्रमेकादशकपालं वैश्वदेवं द्वादशकपालम् बार्हस्पत्यं चरुं वैष्णवं त्रिकपालम् बृहस्पत्यं चरुं वैष्णवं त्रिकपालम् बृहस्पत्यं चरुं वैष्णवं त्रिकपालम् तृतीये संवत्सरे भिजिताय जेत तृतीये संवत्सरे विदिताय जेता तृतीये संवत्सरे विदिताय जेता
यदष्टाकपालो भवत्यष्टाक्षरा गायत्री यदष्टाकपालो भवत्यष्टाक्षरा गायत्री यदष्टाकपालो भवत्यष्टाक्षरा आग्नेयं गायत्रं प्रातः सवनम् आग्नेयं गायत्रं प्रातः सवनम् आग्नेयं गायत्रं प्रातः सवनम् प्रातः सवनमेव तेन दाधार प्रातः सवनमेव तेन दाधार प्रातः सवनमेव तेन दाधार गायत्रीं छन्दो यदेकादशकपालो भवति गायत्रीं छन्दो यदेकादशकपालो भवति गायत्रीं छन्दो यदेकादशकपालो भवति एकादशाक्षरात् त्रिष्टुगैन्द्रं त्रैष्टुभम् एकादशाक्षरात् त्रिष्टुगैन्द्रं त्रैष्टुभम् एकादशाक्षरात् त्रिष्टुगैन्द्रं त्रैष्टुभम् माध्यन्दिनगं सवनम् माध्यन्दिनगं सवनम् माध्यन्दिनगं सवनम् माध्यन्दिनमेव सवनं तेन दाधार माध्यन्दिनमेव सवनं तेन दाधार माध्यन्दिनमेव सवनं तेन दाधार त्रिष्टुभं छन्दो यद्वादशकपालो भवति त्रिष्टुभं छन्दो यद्वादशकपालो भवति त्रिष्टुभं छन्दो यद्वादशकपालो भवति द्वादशाक्षरा जगति वैश्वदेवं जागतम् द्वादशाक्षरा जगति वैश्वदेवं जागतम् द्वादशाक्षरा जगति वैश्वदेवं जागतम् तृतीयसवनमेव तेन दाधार तृतीयसवनमेव तेन दाधार तृतीयसवनमेव तेन दाधार जगतीं छन्दो यद्बार्हस्पत्यश्चरुर्भवति जगतीं छन्दो यद्बार्हस्पत्यश्चरुर्भवति जगतीं छन्दो यद्बार्हस्पत्यश्चरुर्भवति ब्रह्म वै देवानां बृहस्पतिर्ब्रह्मैव तेन दाधार अवै देवानां बृहस्पतिर्ब्रह्मैव तेन दाधार अवै देवानां बृहस्पतिर्ब्रह्मैव तेन दाधार यद्वै एष्णवस्त्रिकपालो भवति यद्वै एष्णवस्त्रिकपालो भवति यद्वै एष्णवस्त्रिकपालो भवति यज्ञो वै विष्णुर्यज्ञमेव तेन दाधार यज्ञो वै विष्णुर्यज्ञमेव तेन दाधार यज्ञो वै विष्णुर्यज्ञमेव तेन दाधार यत्तृतीये संवत्सरे भिजिता यजते यत्तृतीये संवत्सरे विजिता यजते यत्तृतीये संवत्सरे विजिता यजते अभिजित्यै यत्संवत्सरमुख्यं बिभर्ति अभिजित्यै यत्संवत्सरमुख्यं बिभर्ति अभिजित्यै यत्संवत्सरमुख्यं बिभर्ति इममेव तेन लोकज्ञ स्पृणोति इममेव तेन लोकज्ञ स्पृणोति इममेव तेन लोकज्ञ स्पृणोति यद्वितीये संवत्सरे एग्निञ्चिनुते द्वितीये संवत्सरे किञ्चिनुते यद्वितीये संवत्सरे किञ्चिनुते अन्तरिक्षमेव तेन स्पृणोति अन्तरिक्षमेव तेन स्पृणोति
अन्तरिक्षमेव तेन स्पृणोति यत्तृतीये संवत्सरे यजते तृतीये संवत्सरे यजते यत्तृतीये संवत्सरे यजते अमुमेव तेन लोकः स्पृणोति अमुमेव तेन लोकः स्पृणोति अमुमेव तेन लोकः स्पृणोति एतं वै पर आट्नारः एतं वै पर आट्नारः एतं वै पर आट्नारः कक्षीवागम् औषिजो वीतहव्यः अक्षीवागम् औषिजो वीतहव्यः अक्षीवागम् औषिजो वीतहव्यः श्रायसस्त्रसदस्युः शायसस्त्रसदस्युः पौरुकुत्स्यः पौरुकुत्स्यः प्रजाकामा अचिन्वता ततो वै ते सहस्रगं सहस्रम् ततो वै ते सहस्रगं सहस्रम् ततो वै ते सहस्रगं सहस्रम् पुत्रान् विन्दन्त प्रथते पुत्रानविन्दन्त प्रथते पुत्रानविन्दन्त प्रथते प्रजया पशुभिस्तां मात्रामाप्नोति प्रजया पशुभिस्तां मात्रामाप्नोति प्रजया पशुभिस्तां मात्रामाप्नोति यान्ते गच्छन् यान्ते गच्छन् यान्ते गच्छन् य एवं विद्वानेतमग्निं चिनुते एवं विद्वानेतमग्निं चिनुते एवं विद्वानेतमग्निं चिनुते दाधारदृष्टुभमिममेवैवं चत्वारि च आधारदृष्टुपमिममेवैवं चत्वारि च आधारदृष्टुपमिममेवैवं चत्वारि च प्रजापतिरग्निमचिनुता प्रजापतिमग्निमचिनुता प्रजापतिरग्निमचिनुता हरिः ओम् अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष महेश्वर हरिः ओम् ॐ तत्सत्